ओम श्री गणेशाय नमः। अथ श्री गणेशाष्टकम्। लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःख विनाशकाय त्रैलोक्य पूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते। वंदे श्री जगदंबिकां सरस्वतीं, वंदे जगद्व्यापिनीं, वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां, वंदे ब्रह्मस्वरूपिणीं च विमलां, वंदे जगन्मातरां, वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां। अजम निर्मलम निर्गुणम ज्ञान रूपम निराकार संसार सारम परेशम जगन्मंगलम वैश्ववंद्यम पवित्रम प्रभुम सेद्दिदं तं गणेशं नमामि। प्रसन्नम सदा ब्रह्म रूपम तुरीयम सदैकाश्रयम प्राणिनामेकमात्रम परम नित्यम नित्यमानंदकंदम निरीहम प्रभुं सेद्दिदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवा तथा प्रार्थयन्तश्च वेदः गणेशं। गणेशाश्रये सन्ति जीवः समस्तः प्रभुं सिद्धिदं तं गणेशं नमामि। प्रभुं धर्म कामार्थ मोक्ष प्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकाम प्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ। परम दर्शनं मां ददातो यनंत प्रभुं सेद्दिदं तं गणेशं नमामि। प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःख विनाशकाय त्रैलोक्य पूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते। वंदे श्री जगदंबिकां सरस्वतीं, वंदे जगद्व्यापिनीं, वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां, वंदे ब्रह्मस्वरूपिणीं च विमलां, वंदे जगन्मातरं, वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं वैश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्म रूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यं
नित्यमानंदकंदं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवा तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनंत प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांत सारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानंदकंदं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवा तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि
प्रभुं धर्म कामार्थ मोक्ष प्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातो यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः काले शुचिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवः तथा प्रार्थयन्तश्च वेदः गणेशं गणेशाश्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातो यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः काले शुचिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां
वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरं वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवा तथा प्रार्थयन्तश्च वेदः गणेशं गणेशाश्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरं वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं
कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवः तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांत सारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवः तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ
परम दर्शनम माम ददातो यनंत प्रभुम सेद्दिदं तं गणेशं नमामि। प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्री गणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःख विनाशकाय त्रैलोक्य पूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते। वंदे श्री जगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांत सारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःख विनाशिनीं भगवतीं चैतन्यरूपां परां। अजम निर्मलम निर्गुणम ज्ञान रूपम निराकार संसार सारम परेशम जगन मंगलम विश्ववंद्यम पवित्रम प्रभुम सेद्दिदं तं गणेशं नमामि। प्रसन्नम सदा ब्रह्म रूपम तुरीयम सदैकाश्रयम प्राणिनामेकमात्रम परम नित्यमानंदकंदम निरीहम प्रभुम सेद्दिदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सेद्दिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवा तथा प्रार्थयन्तश्च वेदः गणेशं गणेशाश्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि। प्रभुं धर्म कामार्थ मोक्ष प्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकाम प्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परम दर्शनम माम ददातो यनंत प्रभुम सेद्दिदं तं गणेशं नमामि। प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्री गणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःख विनाशकाय त्रैलोक्य पूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते। वंदे श्री जगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांत सारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःख विनाशिनीं भगवतीं चैतन्यरूपां परां। अजम निर्मलम निर्गुणम ज्ञान रूपम निराकार संसार सारम परेशम जगन मंगलम विश्ववंद्यम पवित्रम
प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सेद्दिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवा तथा प्रार्थयन्तश्च वेदः गणेशं गणेशाश्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सेद्दिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवा
तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःख विनाशकाय त्रैलोक्य पूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं वैश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सेद्दिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवः तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःख विनाशकाय त्रैलोक्य पूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते
वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांत सारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरं वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजम निर्मलम निर्गुणम ज्ञान रूपम निराकार संसार सारम परेशम जगन मंगलम विश्ववंद्यम पवित्रम प्रभुम सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्म रूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवः तथा प्रार्थयन्तश्च वेदः गणेशं गणेशाश्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांत सारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरं वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजम निर्मलम निर्गुणम ज्ञानरूपम निराकार संसार सारम परेशम जगन मंगलम विश्ववंद्यम पवित्रम प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्म रूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं
कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवः तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवः तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ
परम दर्शनम माम ददातो यनंत प्रभुम सेद्दिदं तं गणेशं नमामि। प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरं वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि। सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायमाना गणेशं च देवा तथा प्रार्थयन्तश्च वेदः गणेशं गणेशाश्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि। प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनंत प्रभुं सेद्दिदं तं गणेशं नमामि। प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत्। लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदान्तसारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरं वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं
प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवा तथा प्रार्थयन्तश्च वेदः गणेशं गणेशाश्रये सन्ति जीवः समस्तः प्रभुं सेद्दिदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्दिदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्दिदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्दिदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्दिदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्दिदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्दिदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवा
तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्यदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत् लंबोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नांतकाय सुखदाय नमो नमस्ते वंदे श्रीजगदंबिकां सरस्वतीं वंदे जगद्व्यापिनीं वंदे पुस्तकधारिणीं च परमां वेदांतसारांशकां वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरां वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां परां अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसार सारं परेशं जगन्मंगलं विश्ववंद्यं पवित्रं प्रभुं सेद्यदं तं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सेद्यदं तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मंगलं पार्वतीपुत्रमेकं प्रभुं सेद्यदं तं गणेशं नमामि सदूर्वादलं कुमकुमं रक्तपुष्पं तथा चंदनं सुंदरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं यखंडं प्रभुं सेद्यदं तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सेद्यदं तं गणेशं नमामि सदा ध्यायमाना गणेशं च देवः तथा प्रार्थयन्तश्च वेदः गणेशं गणेशास्त्रये सन्ति जीवः समस्तः प्रभुं सेद्यदं तं गणेशं नमामि प्रभुं धर्मकामार्थमोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदं च प्रभुं सेद्यदं तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्त प्रभुं सेद्यदं तं गणेशं नमामि प्रातः कालेषु चिरभूत्वा ये पठन्ति नरः सदा श्रीगणेशाष्टकं स्तोत्रम् सुखदं मोक्षदं भवेत्।